पञ्चदेवतास्तोत्रम् गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु
अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवाशम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवाशम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवाशम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये।
हरौ हरे तीक्ष्णकरे गणेशे सक्तौ न भेदो जगदादिहेतुषु अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भो विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ न भेदो जगदादिहेतुषु अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भो विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ न भेदो जगदादिहेतुषु अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भो विघ्नराजाभिधानसुरान्
एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः। विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावस्यान् कृपावतः। शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवाशम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः। विष्णुशम्भुशिवासूर्या गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्या हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावस्यान् कृपावतः। शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवाशम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधः पतत्ते सुविधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। भासन्त एवं मुनयोच्युताश्रयाः। पंचदेवता स्तोत्रम संपूर्णम। पंचदेवताओं को प्रसन्न करने के लिए नित्य आप पाठ श्रवण करें और हमारे चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री राम।